श्रीसुदर्शनाष्टकम्। श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। प्रतिभटश्रेणिभीषणा वरगुणस्तोमभूषणा जनिभयस्थानधारणा जगतवस्थानकारणा निखिलदुष्कर्मकर्षणा निगमसद्धर्मदर्शना जय जय श्री सुदर्शना जय जय श्री सुदर्शना शुभजगद्रूपमण्डना सुरगणत्रासखण्डना शतमखब्रह्मवन्दिता शतपथब्रह्मनन्दिता प्रतितविद्वत्सपक्षिता भजदहिर्भुग्नलक्षिता जय जय श्री सुदर्शना जय जय श्री सुदर्शना स्फुटतटिज्वालपिञ्जरा पृथुतरज्वालपञ्जरा परिगतप्रत्नविग्रहा पटुतरप्रत्नदुर्ग्रहा प्रहरणग्राममण्डिता परिजनत्राणपण्डिता जय जय श्री सुदर्शना जय जय श्री सुदर्शना निजपदप्रीतसर्गणा निरुपतिस्फीतषड्गुणा निगमनिर्व्यूढवैभवा निजपरव्यूहवैभवा हरिहयद्वेषिधारणा हरपुरप्लोषकारणा जय जय श्री सुदर्शना जय जय श्री सुदर्शना धनुजविस्तारकर्तना जनितमिश्राविकर्तना धनुजविद्यानिकर्तना भजदविद्यानिवर्तना अमरदृष्टस्वविक्रमा समरजुष्टभ्रमिक्रमा जय जय श्री सुदर्शना जय जय श्री सुदर्शना प्रतिमुखालीडबन्धुरा पृथुमहाहेतितन्दुरा विकटमाया बहिष्कृता विविधमाला परिष्कृता स्थिरमहायन्त्रतन्त्रिता दृढतया तन्त्रयन्त्रिता जय जय श्री सुदर्शना जय जय श्री सुदर्शना महितसम्पत्षडक्षरा विहितसम्पत्षडक्षरा षडरचक्रप्रतिष्ठिता सकलतत्त्वप्रतिष्ठिता विविधसङ्कल्पकल्पका विबुधसङ्कल्पकल्पका जय जय श्री सुदर्शना जय जय श्री सुदर्शना भुवननेत्रत्रयीमया सवनतेजस्त्रयीमया निरवधिस्वादुचिन्मया निखिलशक्ते जगन्मया अमितविश्वक्रियामया समितविश्वग्भयामया जय जय श्री सुदर्शना जय जय श्री सुदर्शना द्विजतुष्कमिदं प्रभूतसारं पठतां वेङ्कटनायकप्रणीतं विषमेऽपि मनोरथः प्रधावन् न विहन्येत रथाङ्गदुर्यगुप्तः। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्तगुरवे नमः। श्रीमते निगमान्तमहादेशिकाय नमः।